गणेशाय नमः। श्री गुरुभ्यो नमः। संस्कृतकथा समयस्फूर्तिः। तेनाली रामलिंगः श्रीकृष्णदेवरायस्य आस्थानपण्डितः आसीत्। केनापि वा कारणेन कुपितः महाराजः रामलिंगं गजस्य पादमर्दनेन मारयितुम् आज्ञापयत्। आज्ञापालकाः राजभटाः रामलिंगं वध्यस्थानं नीत्वा भूमौ गर्तं खनित्वा तत्र तं स्थापितवन्तः। आकण्ठं मृत्तिकया गर्तं पूरयित्वा भटाः गजम् आनेतुम् अगच्छन्। तदा तेन मार्गेण कश्चन कुब्जः आगच्छति स्म। सः आश्चर्येण रामलिंगं दृष्ट्वा, महोदय, किमर्थम् एवं गर्ते स्थितवान् इत्यपृच्छत्। चतुरः रामलिंगः, अहमपि कुब्जः अस्मि। कुब्जतायाः निवारणाय वैद्यः एतम् उपायं सूचितवान्। अहं बहिरागन्तुम् इच्छामि, साहाय्यं करोतु। कुब्जता गता वा न वा इति पश्यामि इत्यवदत्। कुब्जः तस्य साहाय्यम् अकरोत्। बहिरागतः रामलिंगः कुब्जतारहितः सुन्दरः दृश्यते। तादृशं रामलिंगं दृष्ट्वा कुब्जः तं प्रार्थितवान्, भोः महोदय, अहमपि कुब्जतायाः निवारणम् इच्छामि, अतः मामपि एवं गर्ते स्थापयतु इति। रामलिंगः तथा कृत्वा पुनरागमिष्यामि इत्युक्त्वा ततः निर्गतवान्। अनन्तरं राजभटाः गजेन सह आगत्य रामलिंगस्य स्थाने कुब्जं विलोक्य आश्चर्येण यः पूर्वमासीत् सः कुत्र, भवान् कः इत्यपृच्छन्। तस्य कुब्जता नष्टा, अतः सः गतवान् इति कुब्जः उक्तवान्। भटाः तं बहिः आनीय तस्य मुखात् प्रवृत्तं विषयं ज्ञात्वा सर्वं विषयं महाराजाय विज्ञापितवन्तः। रामलिंगस्य चतुरतां ज्ञात्वा श्रीकृष्णदेवरायः हसन् रामलिंगं दण्डनात् अमुञ्चत्। धन्यास्मि। स्वस्ति।